నంద్యాల జిల్లా లలితానగర్లోని సంస్కృతి నాంది అపార్ట్మెంట్లో వినాయక చవితి పండుగ సందర్భంగా మహిళలు పెద్ద సంఖ్యలో కుంకుమార్చన చేస్తున్న దృశ్యం. అనంతరం భక్తులకు తీర్థ ప్రసాదాలు పంపిణీ చేశారు. सर्वकार्ये नमः सर्वकामप्रदे नमः सर्वदुःखविमोचने नमः सर्वमृत्युविषये नमः सर्वविघ्ननिवारणे नमः ओम सर्वान्तसुन्दर्ये नमः सर्वसौभाग्यदायिने नमः सर्वार्थदायक स्वामिने नमः गुरुतीर्णयोगिने नमः ओम सर्वज्ञे नमः ओम सर्वशक्ते नमः ओम सर्वेश्वर्यप्रदायिने नमः ओम सर्वज्ञानमये नमः ओम सर्वज्ञानविनाशिने नमः ओम सर्वोदयस्वरूपे नमः ओम सर्वपापहरे नमः ओम सर्वानन्दमये नमः सर्वरक्षास्वरूपिणे नमः सर्वेच्छप्रदे नमः सर्वरक्षाजगत्स्वामिने नमः निगर्भयोगिने नमः ओम वशने नमः ओम कामेश्वर्ये नमः ओम भोजने नमः ओम विमले नमः ओम अरुणे नमः ओम जैने नमः ओम सर्वेश्वर्ये नमः ओम कोलिने नमः ओम सर्वलोकजगत्स्वामिने नमः रहस्ययोगिने नमः वाणे नमः शास्त्रे नमः पात्रे नमः अंकुशे नमः महानारेन्द्रे नमः महाउत्तेजये नमः महाबलमालिने नमः सर्वदिव्यप्रवेशस्वामिने नमः अतिरहस्ययोगिने नमः श्री श्री महाविचारिणे नमः सर्वानन्दमयस्वामिने नमः परापरमहस्ययोगिने नमः त्रिपुरे नमः त्रिपुरेशे नमः त्रिपुरसुन्दर्ये नमः त्रिपुरवासिने नमः त्रिपुराश्री नमः त्रिपुरमालिने नमः त्रिपुरासिद्धे नमः त्रिपुराम्बाये नमः महात्रिपुरसुन्दर्ये नमः महामहेश्वर्ये नमः महामहाराज्ञे नमः महामहाशक्ते नमः महामहाशक्ते नमः महामहाशक्ते नमः महामहाशक्ते नमः महामहाशक्ते नमः महामहाशक्ते नमः महामहाश्रीचन्द्रनगरलाकाग्नि नमस्ते नमस्ते नमो नमः। ఇప్పుడు లక్ష్మీ నమః మహాలక్ష్మీ నమః అక్షతలు వేస్తూ ఉండండి.